कवचस्तोत्रम्। ॐ अस्य श्रीदेवी कवचस्तोत्रमहामन्त्रस्य ब्रह्मऋषिः अनुष्टुप् छन्दः। चामुण्डा महालक्ष्मीर्देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम्। श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः। ह्रां इत्यादि षडङ्गन्यासः। ध्यानम्। सौवर्णाम्बुजमध्यगां त्रिनयनां सौदामिनीं सन्निभां शङ्खं चक्रवराभयं च ददतीम् इन्दोः कलां बिभ्रतीम् ग्रैवेयाङ्गदहारकुण्डलधराम् आगण्डलाद्यैः स्तुतां ध्यायेद्विन्दनिवासिनीं शशिमुखीं पार्श्वस्थपञ्चानना शङ्खं चक्रमधोधनुञ्च ददतीं विभ्रामितां तर्जनीं वामे शक्तिमसीं शरान् कलयतीं तिर्यक्त्रिशूलं भुजैः सन्नद्धां विविधायुधैः परिवृतां मन्त्रीं कुमारी जनैः ध्यायेद्दिष्टवरप्रदां त्रिनयनां सिंहाधिरूढां शिवां वाणीपदैरविमोहितदुष्टदैत्य दर्पाहिदष्टमनुजारिकुलाहितानि तच्छृङ्गमग्गनडनेन विहन्यमाना रक्षां करोतु मम सा त्रिपुरादिवासा शङ्घासि चापशरभिन्नकरां त्रिनेत्रां तिग्मेतरां शुकलया विलसत्किरीडां सिंहस्थितां ससुरसिद्धनुतां च दुर्गां दुर्वानिभां दुरितवर्गहरां नमामि। मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच अस्ति गुह्यमदं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्डेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमादेति षष्ठं कात्यायिनीति च सप्तमं कालरात्रीति महागौरीति चाष्टकम् नवमं सिद्धिधा प्रोक्ता नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्यगधोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नैश्च शोभिताः दृश्यते रथमारूढा देव्यः कोपसमन्विताः शङ्खं चक्रं गदां शक्तिं फलं च मुसलायुधं खेडगं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शार्ङ्गायुधमनुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयान्त्यायुधानीत्थं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी
प्राच्यां रक्षतु मामैन्द्री अग्नेर्यामग्निदेवता दक्षिणे चैव वाराही नैऋतां गड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी रक्षेदुदीच्यां कौभेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद् अधस्ताद्वैष्णवी तदा एवं दशदिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रदः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् उमामूर्धनि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्वशस्विनी नेत्रयोश्चित्रखण्डा च यमखण्डा च नासिके शङ्गिनी चक्षुषोर्मध्ये श्रोत्रयोर्विन्द्यवासिनी कपालौ कालिका रक्षेत् कर्णमूले तु शाङ्गरी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका अधरे चामृतकला जिह्वायां तु सरस्वती दन्तान् रक्षतु कौमारी कण्डमध्ये तु चण्डिका गण्डिकां चित्रगण्डा च महामाया च तालुके कामाक्षी चुबुगं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः खण्डे नलिकां नलकूभरी गड्गधारुण्यभौ स्कन्दौ बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षीं रक्षेन्नळेश्वरी स्तनौ रक्षेन्महालक्ष्मीः मनःशोकविनाशिनी हृदयं ललिता देवी उदरं शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तदा भूतनादा च मेढ्रं मे गुदं महिषवाहिनी कठ्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही च पादपृष्ठे अमितौजसी पादाङ्गुलीः श्रीधरी च पाददस्तलवासिनी नखान् दंष्ट्राकराळी च केशांश्चैवोर्ध्वकेशिनी रोमकूपानि कौबेरी त्वचं भागीश्वरी तदा रक्तमज्जावसामांस्यन्यस्ति मेधांसि पार्वती आन्द्राणी कालरात्री तु पित्तं च मकुटेश्वरी पद्मावती पद्मकोशे खभे चूडामणिस्तथा ज्वालामुखी नगज्ज्वालाम् अभेद्या सर्वसन्दिषु शुक्रं ब्रह्माणि मे रक्षेद् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन्मे धर्मचारिणी प्राणापानौ तथा व्यानं समानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेद् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीः भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेद् विजया सर्वतः स्थिता रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पादमेकं न गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तमाप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः
कवचेनावृतः पुमान् इदं तु देव्याः कवचम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युः विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् आपिचाराणि सर्वाणि मन्द्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चौपदेशिकाः सहजाः कुलजामाला दागिनी शागिनी तदा अन्तरिक्षचरा घोराः दागिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताळाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मनो नदिर्भवेद्राज्ञः तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डलभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं तिष्ठेद् स शैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः इति कवचं समाप्तम्। ॐ नमः चण्डिकादेव्यै नमः।